इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः रूपलाल शर्मा आदौ मुख्य वार्ताः केन्द्रीय गृहमन्त्री अमित शाह अद्य गुजराते चक्रवात प्रभावित क्षेत्राणां वायुयानेन सर्वेक्षणं कृतवान् वित्तमंत्री निर्मला सीतारमण वस्तु सेवा कर पंजीकरण प्रक्रियां सुदृढ़ीकर्तुम् आह्वानम् अकरोत् राष्ट्रपति पदासीना द्रौपदी मुर्मू अद्य सशस्त्र बलानां सैनिकैः रक्षा सज्जतायाः समीक्षाम् अकरोत् एकीकृत परिप्रेक्ष्यस्य च अवधानाय आह्वानम् कृतवती बिपरजॉय इत्याख्य चक्रवात अग्रिम षड्होराभ्यन्तरे निरन्तरं दौर्बल्यम् अधिगच्छति अनेन सहैव गुर्जर राजस्थान प्रान्तयो अतिवृष्टिरपि संभावना वर्तते अपि च क्रीडावार्तायां बैडमिंटन क्रीडायां अद्य जकार्ता नगरे इंडोनेशिया ओपन क्रीडाया पुरूषयुगल क्रीडायां सात्विक सैराज रंकी रेड्डी चिराग शेट्टी इत्यनयो भारतीय युगलम् अन्तिम चक्रे प्राप्नोत् अथ वार्ताः विस्तरेण केन्द्रीय गृहमन्त्री बिपरजॉय चक्रवात कारणात् गुर्जर प्रान्ते जात क्षतेः समीक्षणं करोति गृहमन्त्री गुजरातस्य कच्छ जखाऊ पोत स्थानकस्य चापि समीक्षणं करोति एतस्मिन् अन्तरे गृहमन्त्री प्रभावित परिवारैः सह अपि मेलनम् अकरोत् अनेन सहैव गृहमन्त्री मुख्यमन्त्रिणा भूपेन्द्र पटेलेन अन्यैश्च वरिष्ठाधिकारिभिः सह अपि समीक्षणोपवेशनं कृत्वा स्थितेः निरीक्षणं करोति अवधातव्यं यत् अद्य प्रातःकालादेव उत्तर गुजरातस्य कच्छ सौराष्ट्रादि स्थानेषु अत्यधिक वृष्टिर्जायते गुजरात प्रान्ते जून मासस्य 20 दिनांक पर्यन्तं अल्प मध्य वृष्टिरनुमानं ऋतु विभागेन कृतम् केषुचित् स्थानेषु च अत्यधिक वृष्टिरपि भवितुं शक्नोति तत्र च कच्छ वनासकांठा पाटनादि स्थानेषु अत्यधिक वृष्टिर्भविष्यतीति अनुमीयते कच्छ क्षेत्रस्य अंजार मध्ये नैक स्थानेषु जलौघ स्थितिर्चापि अस्ति वित्तमन्त्रिणा एकस्मिन् उपवेशने वित्त सम्बद्धाधिकारिण संसूचिता यत् ते वस्तु सेवाकर व्यवस्थां ये जना तत्र भ्रष्टाचारं कुर्वन्ति तस्य नियन्त्रणाय प्रौद्योगिक्या साहाय्येन पंजीकरण प्रक्रियां सुदृढां कुर्युरिति अस्य असत्यापित समवाया नैके सन्ति एतादृशा तेषामपि ज्ञानं कृत्वा राष्ट्रव्यापी अभियानस्य आरम्भो भवेत् श्रीमती निर्मला सीतारमणेन वस्तु सेवाकरार्थम् अवैध व्यय चीटिकां निर्माय चौर्यस्य नियन्त्रणाय नवदेहल्यां समीक्षणोपवेशनं विहितम् एतस्मिन् उपवेशने राजस्व सचिव संजय मल्होत्रा केन्द्रीय प्रत्यक्ष कर परिषद अध्यक्षश्च विवेक जौहरी चापि भागं गृहीतवन्तौ तत्र अवधेयं यत् एकादश सहस्राधिका अवैध समवायाः भारते सन्ति तेषां च ज्ञानं जातमस्ति अग्रे इतोऽपि शक्नुवन्ति तेषामपि अवगमनं कृत्वा ते दण्डनीयाः सन्ति अधिकारिभिः वित्तमन्त्री संसूचिता यत् अवैध समवायानां ज्ञानाय कृत्रिमज्ञानाधारित यन्त्राणां प्रक्रियाणां चापि प्रयोगः तेषां समवायानां निग्रहणाय क्रियते राष्ट्रपति पदासीना द्रौपदी मुर्मू अद्य सशस्त्रबलानां सैनिकैः रक्षा सज्जतायाः समीक्षाम् अकरोत् एकीकृत परिप्रेक्ष्यस्य च अवधानाय आवाहनं साकृतवती अनया राफेल योद्धृ विमानानि अन्यानि च विमानानि सम्मेल्य भारतीय वायुसेनायाः आधुनिकीकरणस्य दृढतास्थापनस्य च भूयमानानां प्रयासानां प्रशंसा कृता राष्ट्रपति मुर्मू तेलंगाना राज्यस्य डुंडीगल क्षेत्रे वायुसेना प्रशिक्षण केन्द्रे सफल प्रशिक्षुणां संयुक्त स्नातक पद संचलनस्य समीक्षणानन्तरं स्वीय वक्तव्यम् उद्बोधितवती भारतीय नौसैनी सेनायाः कोस्ट गार्ड इत्यस्य दशाधिकारिभिः वियतनामस्य द्वाभ्यां प्रशिक्षु अधिकारिभ्यां स्वीय उड्डयनं सफलतापूर्वकं पूरितम् ध्यास्पदम् इदं यत् प्रप्रथमवारं भारतीय वायुसेना एकादम्याः भारतस्य राष्ट्रपतिः समीक्षा अधिकारी आसीत् संस्कृतवार्तायाः संस्करणम् इदम् इदानीम् आकाशवाणीतः प्रसार्यते
सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। बिपरजुआ इति आख्यः चक्रवातः अग्रिम षड्होराभ्यन्तरे निरन्तरं दौर्बल्यम् अधिगच्छति। अनेन सहैव गुर्जर राजस्थान प्रान्तयोः अतिवृष्टिरपि संभावना वर्तते। अपि च उत्तर पूर्व दिशां प्रति वर्धमानः अयम् अष्टदश होराभ्यन्तरे अभिभूत क्षेत्रत्वेन परिवर्तितो भविष्यति इति तत्र संभाव्यते। भारतीय ऋतु विज्ञान विभागस्य महानिदेशकः मृत्युंजय महापात्रः अवदत् यत् गुर्जर प्रांत समवर्ति दक्षिण पश्चिम राजस्थाने धोलावीरातः 30-100 किलोमीटर पूर्वोत्तरे दक्षिण पूर्व पाकिस्ताने चापि झंझावातस्य प्रभावः द्रष्टुं शक्यते। तेन इदमपि प्रोक्तं यत् गुर्जर राजस्थान प्रान्तयोः चक्रवात कारणात् वृष्टिर्जायते, तत्र वर्षा ऋतुकाले जायमान वृष्ट्या सह सम्बन्धो नास्ति। ऋतु विभागेन संसूचितं यत् गुजरातस्य कच्छ पाटन बनासकांठा जनपदेषु अतिवृष्टिर्भवितुं शक्नोति। एतस्मिन्नन्तरे गुजरातस्य मुख्यमंत्री भूपेन्द्र सिंह पटेल उच्चस्तरीयम् एकम् उपवेशनं कृत्वा अतिप्रभावित जनपदानां स्थिति समीक्षणम् अकरोत्। क्षतिपूर्ति आयुक्तः आलोक पाण्डे ह्यः जातोपवेशनस्य विषये असूचयत् यत् राज्ये चक्रवात कारणात् जात कुस्थितेः समुचित प्रबन्धनाय वयं सर्वदा सन्नद्धाः तत्पराः च स्मः। अधुना यावत् कस्यापि मृत्योः सूचना नास्ति। गुर्जर सर्वकारः पूर्वनिश्चित योजनानुरूपं लक्षाधिक जनाः सुरक्षित स्थानानि प्रति प्रापिताः। सः अवदत् यत् गुर्जर सर्वकारस्य इतिहासे प्रथमवारं एतावत् व्यापक संख्यया जनाः सुरक्षित स्थानानि प्रति प्रापिताः, तथा च चक्रवात संभावना परिज्ञाय पूर्वम् अपि प्रभावी योजनां कृत्वा तत्र अतिन्यून क्षतिः जाता। श्रीपाण्डे इदमपि अकथयत् यत् चक्रवात कारणात् ये 6,400 ग्रामाः अतीव प्रभाविताः आसन्, तत्र च विद्युत आपूर्तिरपि प्रभाविता आसीत्। तेषु 3,000+ ग्रामेषु अधुना पुनः विद्युत संचारः कारितः, तत्र समुचिततया विद्युत आपूर्तिः पुनः संजायते। अवशिष्ट ग्रामेषु अपि शीघ्रमेव वयं विद्युत व्यवस्थां कल्पयिष्यामः इति तेन प्रोक्तम्। चक्रवात बिपरजॉय कारणात् राजस्थानस्य अनेक जनपदेषु प्रचण्डत्वेन वायुः प्रवहति। अनेन सहैव अतिवृष्टिरपि जायते। ऋतु विभागेन पाली, बाड़मेर, सिरोही, जालोर जनपदेषु अद्य तीव्रजव्येन सहैव अत्यधिक वृष्टिरपि भवितुं शक्नोति इति संभावितम्। तस्मात् कारणात् तत्र रक्त संकेतः अपि घोषितः। जोधपुर, नागौर, उदयपुर, राजसमंद, भीलवाड़ा, अजमेर जनपदेषु अपि नारंग संकेतः समुद्घोषितो वर्तते। प्रधानमंत्री श्री नरेन्द्र मोदी अद्य मासस्य 21 दिनांके न्यूयॉर्कस्थे संयुक्त राष्ट्र मुख्यालये नवम अन्ताराष्ट्रिय योग दिवस समारोहे भागं ग्रहीष्यति। प्रधानमंत्री अस्मिन् अवसरे योग सत्रस्य नेतृत्वं विधास्यति। एकस्मिन् ट्वीट संदेशे संयुक्त राष्ट्र महासभायाः 77वां अध्यक्षः सावा कोरोसी श्री मोदिनम् अतिरिच्य अस्मिन् कार्यक्रमे सम्मिलितं भवितुं स्वकीय प्रशंसामपि व्यक्तीकृतवान्। प्रधानमंत्री श्री नरेन्द्र मोदी उक्तवान् यत् योगः शरीराय, मस्तिष्काय च लाभदायकः भवति, सहैव अयं शक्तिम्, आयामं, शान्तिं च वर्धयति। श्रीमोदी अद्य ट्वीट सन्देश श्रृंखलायां योगं स्वजीवन भागरूपेण स्वीकरणाय, स्वस्वास्थ्यं समेत्य शान्तिं प्रवर्धनाय च जनान् आहूतवान्। प्रधानमंत्री श्री नरेन्द्र मोदी उक्तवान् यत् देशस्य गौरवपूर्णन्यासं पुनरुज्जीवितुं सम्मानयितुं च नेके प्रयासाः विहिताः सन्ति, येन युवसु संस्कृतिना समं दृढ सम्बन्धं स्थापितम् अभवत्। श्रीमोदी अद्य ट्वीट सन्देशे उक्तवान् यत् देशवासिनः भारतस्य समृद्ध विविध संस्कृतौ गर्वम् अनुभवन्ति। क्रीडावार्तायां बैडमिंटन क्रीडायां अद्य जकार्ता नगरे इण्डोनेशिया ओपन पुरुषयुगल क्रीडायाः सात्विक सैराज, रंकी रेड्डी, चिराग शेट्टी इति एतयोः भारतीय युगलम् अन्तिम चक्रे प्रविष्टम्। एकघण्टां 7 निमेषं यावत् अन्तिम चरणे भारतीय युगलम् कोरिया देशस्य युगलम् कांग मिन ह्युक, सेओ सियोंग जे च इत्यनयोः 17-21, 21-19, 21-18 इति अंकैः पराजितवत् इति वार्ताः।